सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। 12 श्लोकः। आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा। पदच्छेदः। आस्थितः अथ महरालये यदा शेषवक्त्रदहनोष्मणा अर्द्यते ईयते भवदुपाश्रयः तदा वेधसः पदम् अतः पुरा एव वा। अन्वयः। अथ महरालये आस्थितः यदा शेषवक्त्रदहनोष्मणा अर्द्यते तदा भवदाश्रयः वेधसः पदम् ईयते वा अतः पुरा एव वेधसः पदमीयते। भवत्परः ध्रुवपदान्तम् ईयते इति वयम् 11 श्लोके ज्ञातवन्तः। ध्रुवपदप्राप्ति अनन्तरं योगिनः गतिं दर्शयति अत्र। ध्रुवलोकात् ब्रह्मलोकप्राप्तिम् आह। अथ ध्रुवपदप्राप्ति अनन्तरं ध्रुवपदतः महर्लोकं प्राप्तस्य योगिनः स्थितिं विवृणोति। अथ महरालये आस्थितः महर्नामके आलये लोके भूभुवस्वः महर्जनस्तपः सत्यम् एते 7 ऊर्ध्वलोकाः। भूः भुवः स्वः अनन्तरं महः। कल्पायुषां भृग्वादीनाम् आस्थानमस्ति महर्लोकः। तत्र भृगुमहर्षिसदृशानां वासस्थाने मरीचिः अत्रिः अंगिराः पुलस्त्यः पुलः क्रतुः वसिष्ठः इत्यादीनां सप्तर्षीणां स्थाने तेषां ऋषीणाम् आयुर्दैर्घ्यं भवति। कल्पः आयुः। कल्पः नाम ब्राह्मं दिनं, ब्रह्मदेवस्य एकं दिनं। कल्पायुषः विबुधाः रमन्ते तत्र इति भागवते उच्यते। तस्मिन् महरालये आस्थितः सुखेन वसन् सः क्रममुक्त्याग्रही जीवः यदा यस्मिन् काले शेषवक्त्रदहनोष्मणा अर्द्यते शेषस्य अनन्तस्य आदिशेषस्य वक्त्रे मुखे वर्तमानः दहनः अग्निः तस्य ऊष्मणा आतपेन शेषनागस्य वदनात् अग्निः उद्गच्छति। तया अग्नितापपीडया। कदा अग्निः उद्वमति? नैमित्तिकप्रलयकाले। तदा नैमित्तिकप्रलयकाले त्रैलोक्यं भूः भुवः स्वः त्रैलोक्यं नश्यति। त्रैलोक्यदाहाय अनन्तस्य यः ऊर्ध्वशिखः उज्ज्वलन्मुख अग्निः तस्य ऊष्मणा उष्णेन अनन्तस्य मुखात् त्रैलोक्यदाहाय निर्गतः अग्निः ऊर्ध्वशिखः वर्धते। तेन अग्निना त्रैलोक्यं दह्यमानं निरीक्ष्य तस्य ऊष्मणा च यदा अर्द्यते, अर्द्यते नाम पीड्यते, अर्ध हिंसायां भावकर्मणोः यदा पीड्यते तदा भवदुपाश्रयः भवान् उपाश्रयः यस्य सः भवन्तम् ईश्वरमेव शरणं गतः सन् सः वेधसः पदम् ईयते। वेधसः ब्रह्मणः पदं स्थानं। वेधसः स्थानं कुत्र? सत्यलोकः। तो सत्यलोकम् ईयते प्राप्नोति। मध्ये जनलोकः तपोलोकश्च स्तः। अतः जनलोकं तपोलोकं च अतिक्रम्य
सत्यलोकम् अथवा ब्रह्मलोकं प्राप्नोति इति अवगन्तव्यम्। भवदुपाश्रयः वेधसः पदम् ईयते कदा? शेषवक्त्रदहनोष्मणा यदा अर्द्यते तदा। ईयते नाम प्राप्नोति। ईङ् गतौ इत्यस्मात् लट्लकारे आत्मनेपदे प्रथमपुरुष एकवचनं रूपम्। सः भवदुपाश्रयः भृग्वादिभिः ऋषिभिः सह जनलोकं तपोलोकं च अतीत्य ब्रह्मसभां प्रविशति इत्यर्थः। श्रीमद्भागवते द्वितीये स्कन्धे द्वितीये अध्याये श्लोकोऽस्ति। अथो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य जीवं निर्याति सिद्धेश्वरजुष्टधिक्ष्ण्यं यद्वै परार्थ्यं तदु पारमेष्ठ्यम् इति। अनन्तरं सः योगी आदिशेषस्य मुखाग्निना लोकं दन्दह्यमानं दृष्ट्वा यत् परार्थ्यं सिद्धेश्वराणां वासस्थानं तत् पारमेष्ठ्यं ब्रह्मलोकं प्रयाति इत्यर्थः। वा अथवा अतः पुरा एव वेधसः पदमीयते। अतः शेषवक्त्रदहनोष्मपीडातः अस्मात् पीडायाः पुरा एव, पुरा नाम प्राक्, शेषवक्त्रदहनोष्म पीडायाः पूर्वमेव वेधसः पदम् ईयते, ब्रह्मलोकं प्राप्नोति। कः? भवदुपाश्रयः। अत्र महरालये उषित्वा शेषमुखाग्नेः पीडायाः पुरा इति वा महरालयात् पूर्वं विद्युल्लोकतः एव वेधसः पदम् ईयते इति वा अवगन्तव्यम्। अर्थात् अत्र गतिविकल्पोऽस्ति। अग्निः, वासरः, शुक्लपक्षः, उत्तरायणमासाः इत्येतेषाम् अधिष्ठानदैवतैः क्रमेण ध्रुवलोकपर्यन्तं प्रापितः सः ध्रुवलोकात् महर्लोकं प्राप्नोति। तत्र सुखेन बहुकालं वसति। यदा अनन्तस्य मुखाग्नितः पीडामनुभवति तदा महर्लोकतः जनलोकं तपोलोकं च अतिक्रम्य सत्यलोकम् अथवा ब्रह्मलोकं प्राप्नोति। कदाचित् पीडायाः प्रागेव महरालयतः ब्रह्मलोकं प्राप्नोति। अन्यथा किं करोति? यदि अयं त्वरितं त्वत्पदं भगवत्पदं जिगमिषुः गन्तुम् इच्छुः भवति तर्हि विद्युल्लोकावधिगतं येनं योगिनं ब्रह्माज्ञया यः कश्चित् अमेयवपुः ब्रह्मलोकात् आगत्य विद्युल्लोकमार्गेण शक्र प्रजापति लोकमार्गेण च नीत्वा विरजानदीं तारयित्वा ब्रह्मलोकं प्रापयति। तदा च अयं दिव्यशरीरो भवतीति उपनिषदि। 11 श्लोकस्य अध्ययन अवसरे वयम् उपनिषदि यः क्रमः दत्तः तं ज्ञातवन्तः। कथमासीत्? मासेभ्यः संवत्सरं, संवत्सराद् आदित्यम्, आदित्यात् चन्द्रमसं, चन्द्रमसो विद्युतं, तत्पुरुषो अमानवः स एनान् ब्रह्म गमयत्येष देवयानः पन्था इति। अग्निः, वासरः, शुक्लपक्षः, उत्तरायणमासाः इत्यादीन्, ततः संवत्सरं, संवत्सराद् आदित्यम्, आदित्यात् चन्द्रमसं, चन्द्रमसो विद्युतं, तत्र कश्चन अमानवः पुरुषः एनान् उपासकान् ब्रह्म अथवा सत्यलोकं गमयति इति। तर्हि ते ध्रुवलोकं वा महर्लोकं वा न गच्छन्ति। ततः पूर्वं विद्युल्लोकादेव सत्यलोकं प्राप्नोति। केनचित् अमानवेन पुरुषेण सह शक्रः नाम इन्द्रः, इन्द्रलोकं, पुनः प्रजापति लोकमार्गेण विरजानदीं तारयित्वा सत्यलोकं प्राप्नोति।
नैमित्तिकप्रलयकाले अनन्तस्य मुखात् अग्निः उद्वमति इत्युक्तम्। प्रलयः कः? कति विधाः सन्ति? प्रलयः नाम प्रलीयते, क्षीयते जगदस्मिन्निति प्रलयः। नित्य नैमित्तिक प्राकृत आत्यन्तिक भेदेन चतुर्धा अस्ति प्रलयः। नैमित्तिक प्रलयः कदा भवति? कल्पान्ते भवति। कल्पः नाम ब्राह्मं दिनं, ब्रह्मदेवस्य एकं दिनं। भागवते 12 स्कन्धे श्लोकोऽस्ति। चतुर्युगसहस्रं च ब्रह्मणो दिनमुच्यते स कल्पो यत्र मनवश्चतुर्दश दिशांपते। चतुर्युगसहस्रं ब्रह्मणः दिनम् इति उच्यते। कृतयुगं, त्रेतायुगं, द्वापरयुगं, कलियुगम्। एतेषां चतुर्णां युगानां सहस्रं। चतुर्युगसहस्रसमाप्तौ ब्रह्मदेवस्य एकं दिनं समाप्तं भवति। तस्य दैनन्दिनकल्पः इति नाम। तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि। तदन्ते नाम कल्पान्ते प्रलयः। ब्रह्मदेवस्य रात्रिः अपि तावान् कालः भवति। कल्पान्ते त्रयः लोकाः प्रलयाय हि कल्पन्ते। त्रैलोक्यं नश्यति। भुवः स्वः। त्रैलोक्यं नश्यति। एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् शेते अनन्तासनो विश्वम् आत्मसात्कृत्य चात्मभूः। एषः नैमित्तिकः प्रलयः इति उच्यते। नैमित्तिकप्रलयसन्दर्भः एव अस्मिन् नारायणीयश्लोके सूचितः। कल्पान्ते शेषनागस्य मुखात् त्रैलोक्यदाहाय अग्निः उद्वमति। त्रैलोक्य अनन्तरमस्ति खलु महर्लोकः। अतः महर्लोके अपि उष्णपीडा भवति। यदा उष्णपीडा भवति तदा योगी महर्लोकतः वेधसः पदम् ईयते इति। द्वितीयः प्रकारः प्रलयः ब्रह्मप्रलयः अथवा महाप्रलयः अथवा प्राकृतप्रलयः। अयं प्रलयः तदा भवति यदा ब्रह्मदेवस्य जीवनकालस्य द्वयोः परार्थयोः अन्ते परस्य ब्रह्मणः आयुषः अर्धम् अस्ति, परार्धः 50 वर्षाणि। ब्रह्मदेवस्य आयुः द्विपरार्धः 100 वर्षाणि। तस्य आयुषः समाप्तौ प्राकृतप्रलयः भवति। अत्र वर्षमित्युक्ते मनुष्याणां वर्षं नास्ति। ब्रह्मदेवस्य एकं दिनं चतुर्युगसहस्रमस्ति। रात्रिरपि तथैव। एवं प्रकारेण गणयामश्चेत् एकस्य वर्षस्येव अतीव दैर्घ्यं भवति। वर्षाणां शतस्य दैर्घ्यं तु चिन्तनातीतमस्ति। तस्मिन् प्राकृतप्रलये ब्रह्मलोकोऽपि नश्यति। ब्रह्मदेवेन सह सर्वे 14 लोकाः नश्यन्ति। द्विपरार्धे त्वतिक्रान्ते ब्रह्मणः परमेष्ठिनः तदा प्रकृतयः 7 कल्पन्ते प्रलयाय वै। परमेष्ठिनः ब्रह्मणः द्विपरार्धे अथवा महाकल्पे अतिक्रान्ते नाम 100 वर्षसमाप्तौ 7 प्रकृतयः प्रलयाय कल्पन्ते। एषः प्राकृतिकः प्रलयः यत्र ब्रह्माण्डः लीयते। नैमित्तिकप्रलयः कल्पान्ते भवति। प्राकृतप्रलयः महाकल्पान्ते च भवति। एतौ द्वौ मुख्यौ प्रलयप्रकारौ प्रायः नारायणीये सूचितौ।
प्राकृतप्रलयम् अग्रिमे श्लोके प्रतिपादयिष्यति। प्रलयस्य इतोपि द्वौ प्रकारौ स्तः। अग्रिमः नित्यप्रलयः। भागवते उच्यते नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तप उत्पत्तिप्रलयावेके सूक्ष्मज्ञाः सम्प्रचक्षते। ब्रह्मादीनां सर्वभूतानामपि नित्यदा सदा उत्पत्तिप्रलयौ स्तः इति। कथम्? अग्रिमश्लोकः अस्ति कालस्रोतो जवेनाशु ह्रियमाणस्य नित्यदा परिणामिनाम् अवस्थास्ता जन्मप्रलयहेतवः। कालप्रवाहस्य वेगेन नित्यं देहादेः नाशः भवति। बाल्यं यौवनं वार्धक्यं मरणम् एवं प्रकारेण सर्वेषां चराचराणां प्रतिक्षणं संयोगवियोगौ भवतः परिवर्तनानि अनुक्षणं भवति। अयं नाशः नित्यप्रलयः। अग्रे आत्यन्तिकप्रलयः नाम आत्मज्ञानेन ब्रह्मसाक्षात्कारः। अज्ञानं मायां विवेकशस्त्रेण छित्त्वा यदा अवतिष्ठते तम् आत्यन्तिकं संप्लवम् आहुः। एकं सत् विप्राः बहुधा वदन्ति ब्रह्म सत्यं जगन्मिथ्या एवंविधम् आत्मज्ञानं यदा भवति तदा सः संसारात् मुच्यते। तस्य आत्यन्तिकप्रलयः इति अभिज्ञा। उपसंहारश्लोकोऽस्ति भागवते नित्यो नैमित्तिकैश्च तथा प्राकृतिको लयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी इति प्रलयनिरूपणम् उपसंहरति भागवते। अग्रिमे दशकेऽपि प्रलयप्रसङ्गः वर्तते। अतः प्रलयप्रकारविषये सामान्य ज्ञानम् अस्ति चेत् सरलं भवति। अस्तु, अस्य नारायणीयश्लोकस्य आशयं पुनः पश्यामः। महरालयम् आस्थितः जीवः बहुकालपर्यन्तम् इत्युक्ते शेषवक्त्रदहनोष्म प्राप्तिपर्यन्तं तत्र सुखं निवसति। अन्ते यदा शेषवक्त्रदहनोष्मणा पीडाम् अनुभवितुम् आरभते तदा सः भृग्वादिभिः सह ततः जनलोकं गत्वा पुनः तदुपरि तपोलोकम् एवं क्रमेण ब्रह्मलोकं च गच्छति। अथवा यस्तु त्वरितं त्वत्पदं जिगमिषुः भवति तं विद्युल्लोकावधिगतं ब्रह्माज्ञया कश्चित् अमेयवपुः ब्रह्मलोकात् आगत्य विद्युल्लोकमार्गेण पर्जन्य शक्र प्रजापतिमार्गेण च नीत्वा विरजानदीं तारयित्वा ब्रह्मलोकम् अथवा सत्यलोकं प्रापयति। तदा सजीवः दिव्यशरीरः सम्पद्यते इति पुराणेषु प्रसिद्धम् इति सारः। पुनः श्लोकं पठामः। आस्तितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं। धन्यवादः।